स्वयं भुवे नमस्तुभ्य उत्पाद्यात्मानमात्मने स्वात्मनैव तथोद्भूत वृद्धये चिन्त्यवृद्धये नमस्ते जगताम्पत्ये लक्ष्मीभर्त्रे नमो नमः पितांवर नमस्तुभ्यम् नमस्ते वदतां वर कामशत्रुघणं देव कामनन्ति मनीषिणः कामानमत्सुरे मौलि वामालाभ्यर्चितक्रमं ध्यानद्रुहण निर्भिन्न घटघाति महातरुः अनन्त जयादासीरनन्दजि त्रैलोक्यनिर्जयावाप्त दुर्दर्पमति दुर्जयम् मृत्युराजं विजित्यासि चि मृत्युञ्जयो भवान् विभूताशेषु संसार बन्धनो भव्यबान्धवः त्रिपुरारस्वमेवासि जन्म मृत्युचरान्तकृलविषयाशेष तत्त्वभेदात्कृथोत्थितम् केवलाख्यन्ददच्चक्षुष त्रिनेत्रोऽसि त्वमीषितः त्वामन्धकान्तकम्प्राभ मोहान्धासुरमर्दनात् अर्धन्ते ते नारयो यस्मात्यर्ध नारीश्वरोऽस्यतः शिवः शिव पदाभ्यासात् दुरितारिहरो हरः शङ्करः कृतशं लोके शम्भवस्त्वम् भवन् सुखे वृषभोऽसि जगजेष्टः पुरुगुणोदयैः पुरु नाभेयो नाभि सम्भूते ऋक्ष्वापुकुलनन्दनः त्वमेकः पुरुषस्कन्धस्त्वन्द्वे लोकस्य लोचने तन्त्रधा बुद्धसन्मार्गस्त्रिज्ञानुधारत चतुःशरणमाङ्गल्य मूर्तिस्कं चतुरस्रथीः पञ्च ब्रह्ममयो देव पावनस्त्वं पुनीहि मां स्वर्गावतरणे तुभ्यं सत्यो जातात्मने नमः जन्माभिषेक वामाय वामदेव नमोऽस्तु दे सुनिष्कान्तावघोराय परं प्रशममीयुषे केवलज्ञानसंसिद्धा ईशानाय नमोऽस्तु दे पुरस्तत्पुरुषत्वेन विमुक्तिपदभागिने नमस्तत्पुरुषावस्थां भाविनी तेज्य बिभ्रते ज्ञानावरणनिर्ह्रासान् नमस्ते नन्दचक्षुषे दर्शनावरणोच्छेरान् नमस्तेऽनन्ददृष्मने नमो दर्शनमोहग्ने क्षायिकामलदृष्टये नमश्चारित्रमोहग्ने विरागाय महौजसे नमस्ते नन्दवीर्याय नमो नन्तसुभात्मने नमस्तेऽनन्दलोकाय लोकालोकावलोकिने नमस्ते नन्ददानाय नमस्ते नन्दलभये नमस्तेनन्दभोगाय नमो नन्तोपभोगिने नमः परमयोगाय नमस्तुभ्यमयोनये नमः परमपूताय नमस्ते परमशये नमः परमविद्याय नमः परमतच्चिरे नमः परमतत्त्वाय नमस्ते परमात्मने नमः परमरूपाय नमः परमतेजसे नमः परममार्गाय नमस्ते परमेष्ठिने परमर्धिजुषेधाम्नि परमज्योतिषे नमः नमः पारे तमः प्राप्म्ये परतरात्मने नमः क्षीणकलङ्काय क्षीणबन्ध नमोऽस्तु ते नमस्ते क्षीणमोहाय क्षीणदोषाय ते नमः नमः सुगतये सुगतयेतुभ्यं शोभनां नमस्ते नमस्तेन्द्रियज्ञान सुखायामिन्द्रियात्मने काय बन्धननिर्मोक्षा दकायाय नमोऽस्तु ते नमस्तुभ्यमयोगाय योगिनामधियोगिने अवेदाय नमस्तुभ्य मकषायाय परम संज्य ते नमः नमः परमयोगीन्द्र वन्दिताङ्गद्वयायते नमः परमविज्ञान नमः परमसंयम नमः परमदृग्दृष्ट परमार्थाय तायिने नमस्तुभ्यमलेश्याय शुद्धलेश्यांशकस्पृशे नमो भवेतरावस्था व्यतीताय विमोक्षिणे संज्ञसंज्ञ द्वयावस्था नमस्ते वीतसंज्ञाय नमः क्षायिकदृष्टये अनाहाराय तृप्ताय नमः परमभाजुषे गतीताशेषु दोषाय भवाब्भिः पारमीयुषे अजराय नमस्तुभ्यम् नमस्ते सादजन्मने अमृत्यवे नमस्तुभ्य मचनायाक्षरात्मने अलमास्ताङ्गुणस्तोत्र गुणाः त्वाम् नाम स्मृतिमात्रेण पर्युपासि शामहे एवं स्तुत्वा जिनं देवम् भक्त्या परमया सुधीः पठेदष्टोत्तरन्नाम्नाम् पापशान्तये इति सहस्रनामस्तोत्र प्रस्तावना प्रसिद्धाष्टसहस्रेद्ध लक्षणम् त्वाङ्गिराम्पत नाम्नामष्टसहस्रेण तौष्णुमोऽभीष्टसिद्धये क्षीमान् स्वयम्भूर्विषवः शम्भवः शम्भुरात्मभूः स्वयम् प्रभः प्रभव भोक्ता विश्वभूरपुनर्भव विश्वात्मा विश्वलोकेशो विश्वतश्चक्षुरक्षरः विश्वविद्विश्वविद्येशो विश्व विश्वयोनिरनश्वरः विश्वविश्वा विदुर्धाता विश्वेशो विश्वलोचनः विश्वव्यापी विश्वव्यापीविधिर्देधाः शाश्वतो विश्वतोमुखः विश्वकर्मा जगद्येश्वरो विश्वमूर्तिर्जिनेश्वरः विश्वदृग्विश्वभूतेशो विश्वज्योतिरनीश्वर जिनो जिष्णुरमेयात्मा विश्वरीशो जगत्पतिः अनन्तजिरचिन्त्यात्मा भव्यबन्धुरबन्धनः विवादिपुरुषो ब्रह्मा च ब्रह्ममयः शिवः परः परतरः सूक्ष्मः परमेश्व सनातनः स्पयुञ्ज्योतिरजो जन्मायो निरयो निज मुहारिर्विजयी जेता क्षणचक्रीपया व्रजः प्रशान्तारिरनन्तात्मा योगी ब्रह्म योगीश्वरार्चितः ब्रह्मविद्ब्रह्म तत्पज्ञो ब्रह्मोद्याविद्यतीश्वरः सिद्धो बुद्धः प्रबुद्धात्मा सिद्धासः सिद्धशासनः सिद्ध सिद्धांत विधेय सिद्धसाध्यो जगद्धि सहिष्णुरच्यु नंद प्रभु विष्णु भवोद्द्द्द्द्भव प्रभुष्णुरजरो ज्यो राजुशरो व्यय विभासुर संभूषु अयम भूषु पुरातन परमा परमेश्वर श्रीमदार विश दिव्य भाषा पतिर्दिव्य कूतवाक्पूतशासनः कूतात्मा परमज्योतिर्धर्माध्यक्षोदमीश्वरः श्रीपतिर्भगवानर्हन् नजा विरजा शुचिः पीथकृ केवलीशानः पूजार्हस्नातकोमलः अनन्तदीप्तिर्ज्ञानात्मा अयं बुद्धः प्रजापतिः मुक्तः शक्तो निराबाधो निष्कलो भुवनेश्वरः निरञ्जनो जगज्योतिर्निरुक्तोक्तिर्निरामयः अचलस्थितिरक्षोभ्यः कूटस्थः स्थाणुरक्षयः अग्रणीर्ग्रामणीर्नेता प्रणेता न्यायशास्त्रकृत् शास्त्राधर्मपतिर्धर्म्यो धर्मात्मा धर्मतीर्थकृत् वृषध्वजो विषाधीशो वृषकेतुर्विषायुधः वृषो वृषपतिर्भर्ता वृषभाङ्को विषोद्भवः हिरण्यनाभिर्भूतात्मा भूतभृद्भूतभावनः प्रभवो विभवो भास्वान् भवो भावो भवान्दगः हिरण्यगर्भः श्रीगर्वः प्रभूतविभवो भवः स्वयं प्रभु प्रभूतात्मा भूतनाथो जगत्प्रभुः सर्वादिः सर्वदिक्सार्वः सर्वज्ञः सर्वदर्शनः सर्वात्मा सर्वलोकेशः सर्ववित् सर्वलोकज सुगतिः सुश्रुतः सुश्रुवाक्सूरपुश्रुतः विश्रुतो विश्वतः पादौ विश्वशीर्षः चचिश्रवाः सहस्रशीर्षः क्षेत्रज्ञः सहस्राक्षः सहस्रपात् भूतभव्यभवद्भर्ता विश्वविद्यामहेश्वर इति दिव्यादिशतम् कविष्ठस्तविरोच्चेष्ठः कष्ठः प्रेष्ठो वरिष्ठभिः श्रेष्ठो गरिष्ठो बन्धिष्ठः श्रेष्ठो निष्ठो गरिष्ठभिः विश्वकृद्विश्व श्रीविश्वे विश्वविश्वनायकः विश्वासी विश्वरूपात्मा विश्वजिद्विजितान्तकर विभागो विभयो वीरो विशोको विजरो जर विरागो विरतो सन्तु विविक्तो वेगमजर विनेयजनदाबन्ध विनीनाशेष योगो योग विद्विद्वान् विधाता सुविधिः क्षान्तिभाक् पृथिवी मूर्तिः क्षान्तिभाक् लिलात्मकः वायुमूर्तिरसङ्गात्मा पन्यमूर्तिरधर्मभक्ति सुयज्ञायजमानात्मा उवासु प्रामपूजितः पृथ्वीयज्ञपतिर्यज्ञो यज्ञाङ्गमवतं भवे योगमूर्तिरमूर्तात्मा निर्लेपो निर्मलोचलः सोममूर्तिः सुसौम्यात्मा सूर्यमूर्तिर्महाप्रभः मन्त्रविन्मन्त्र कृन्मन्त्रे मन्त्रमूर्तिरनन्तः स्वतन्त्रस्तन्त्र कृद्वन्तः सुतान्तान्तः कृतान्तकृतीकृतार्थः सत्कृत्यः कृतकृत्यः कृतः प्रदुः नित्यो मृत्युञ्जयो मृत्युभ्रमृतात्मा वितोद्भवः ब्रह्मनिष्ठः परं ब्रह्म ब्रह्मात्मा ब्रह्मसम्भवः महाब्रह्मपद ब्रह्मे महाब्रह्मपदेश्वरः सुप्रसन्नः प्रसन्नात्मा ज्ञानधर्मदमप्रभु प्रशमात्मा प्रशान्तात्मा पुराणपुरुषोत्तमःष्टादिशतम् महाशोकध्वजो शोकः सः स्रष्टा पद्मविष्टरः पद्मेशः पद्मसम्भूतिः पद्मनाभिरनुत्तरः पद्मयोनिर्जगद्योनि विद्यः स्तुत्यः सुतीश्वरः कवनार्हो हृषे केशो चिगजेयः ततः प्रियः गण्यः पुण्यो गुणाग्रणीः गुणाकरो गुणाम्भोधिर्गुणज्ञो गुणनायकः गुणाधरी गुणोच्छेरी निर्गुणः पुण्यगीर्गुणः शरण्यः पुण्यवाक्पूतो वरेण्यः पुण्यनायकः अगण्यः पुण्यधीर्गुण्यः पुण्यकृत्पुण्यशासनः धर्मारामो गुणग्रामः पुण्यापुण्यनिरोधकः पापापेतो विपापात्मा विपाप्मा वीतकल्मषः निर्बन्धो निर्मदः शान्तो निर्मोहो निरुपद्रवः निर्निमेषो निराहारो निष्क्रियो निरुपप्लवः निष्कलङ्को निरस्तैना निर्धूतादा निराश्रवः विशालो विप्लज्ज्योति शतलोचिन्त्य वैभवः सुसंवृतः सुगुप्तात्मा सुगुप्नयतद्ववित् एकविद्यो महाविद्यो सुनिः परिवृढःपदे धीशो साक्षी विनीता विहतान्तदः पितापितामहः पाता पवित्रः पावनो गतिः ताताभिषद्वरो वर्यो रदः परमः पुमार कविः पुराणपुरुषो वर्षीयानशभक्पुर प्रतिष्ठाप्रसबोधेत भुवने च पितामहः इति महाविशदम् श्रीवृक्षलक्षणः श्लक्ष्णो लक्षण्यः शुभलक्षणः निरक्षः पुण्डरीकाक्षः पुष्कलः पुष्करीक्षणः सिद्धितः सिद्धसङ्कल्पः सिद्धात्मा सिद्धसाधनः बुद्धबोध्यो महाबोध वर्धमानो महर्धिकः वेदाङ्गो वेदविग्वेद्यो जातरूपो विदाम्बरः वेदवेद्यः स्वसंवेद्यो विवेदो वदताम्बरः अनादिनिधनो व्यक्तो व्यक्तवाक् व्यक्तवाक्व्यक्तशासन युगादिकृद्युगाधारो युगादिर्जगदादिजः धीन्द्रो महेन्द्रोतीन्द्रियार्थदृक् अनीन्द्रियोऽहमिन्द्राज्यो महेन्द्रमहितो महा उद्भवः कारणं कर्ता पारगो भवतारग अवायो गहरङ्गुयम् परार्घ्यः परमेश्वर अनन्तर्धिरमीयर्ति प्रचिन्त्यर्धिः समग्रधीः प्राग्रः प्राग्रहरोग्यग्रः प्रत्यग्रोग्योऽग्रमोऽग्रजः महातपा महातेजा महोदर्को महोदयः महायशा महाधामा महासत्त्वो महाधृतिः महाधैर्यौ महावीर्यौ महासम्पन्महाबलः महाशक्तिर्महाज्योतिर्महाभूतिर्महाद्युतिः महामतिर्महानीतिर्महाक्षान्तिर्महादयः महाप्राज्ञो महाभागो महानन्दो महाकविः महामहामहाकीर्ति महाकान्तिर्मपि महाधानो महाज्ञानो महायोगो महागुणः महामहापतिः प्राप्त महाकल्याणपञ्चकः महाप्रभुर्महाप्राति हर्याधीशो महेश्वरः इति श्रीभुक्षादिशतम् महामुनिर्महामौनि महाध्यानो महा महादमः महाक्षमो महाशीलो महायज्ञो महामघः महाव्रतपतिर्मह्यो महाकान्तिधरो महा महा दिवः महामैत्रीमयो मेयो महोपायो महोमयः महाकारुणिको मन्ता महामन्त्रो महायतिः महानादो महाघोषो महेज्यो महसाम्पतिः महाधरधरो धुर्यो महौदार्यो महिष्ठवा महात्मा महसान्धामो महर्षिर्महितोदयः महाक्लेशाङ्कुशूरो महाभूतपतिर्गुरुः महापराक्रमो नन्दो महाक्रोधविपुर्वशी महाभवाब्धिसन्तारि महाभोभाद्रिसूदनः महागुणाकरः क्षान्तो महायोगीश्वरः शमी महाध्यानपतिर्ध्यातो महाधर्मा महाव्रतः महाकर्मारिहात्मज्ञो महादेवो महेशिता सर्वक्लेशापहः साधुः सर्वदोषहरो असङ्ख्येयो क्रमेयात्मा क्षमात्मा प्रशमाकरः सर्वयोगीश्वरो श्रुतात्मा सर्वयोगीश्वरोचिन्त्यः श्रुतात्माविश्वरश्रवाः कान्तात्मादमतीर्थेशो योगात्माज्ञानसर्वगः प्रधानमात्मा प्रकृतिः परमः परमोदयः दक्षीणबन्धः कामारिः क्षेमकृ क्षेमशासनः प्रणवः प्रणयः प्राणः प्राणरः प्राणतेश्वरः प्रमाणं प्रणिभिर्दक्षो दक्षिणो भर्युरध्वरः आनन्दो नन्दनो नन्दो वन्द्यो निन्द्योऽभिनन्दनः कामुकामदः काम्यः कामधेनुररिञ्जयः इति महामुन्यादिशतम् असंस्कृतसु संस्कारः प्राकृतो वैकृतान्तकृत अन्तकृतान्तगुः कान्तश्चिन्तामणिरभिषदः अजितोजितकामारि रमितोमितुशासनः चतक्रोधो जितामित्रो जितत्लेशो जितान्तकः जिनीन्द्रः परमानन्दो मुनीन्द्रो दुन्दुभिस्वनः महेन्द्रवन्द्यो योगीन्द्रो यतीन्द्रो नाभिनन्दनः नाभेयो नाभिजो जातः सुक्रतो मनुरुत्पमः अभेद्यो नत्ययो नाश्वा नधिको विभुरुसुगीः सुमेधा विक्रमी स्वामी दुराधर्षो निरुत्सुकः विशिष्टः शिष्ट प्रत्ययः कामनो नगः क्षेमि क्षेमङ्करो क्षय्यः क्षेमधर्मपतिः क्षमे अग्राह्यो ज्ञाननिग्राह्यो ध्यानगम्यो निरुत्तरः सुकृतिधातुर्ज्यार्हः सुनयश्चतुरानः श्रीनिवासश्चतुर्वक्तश्चतुरास्यश्चतुर्मुखः सत्यात्मा सत्यविज्ञानः सत्यवाक्सत्यशासनः सत्याशीः सत्यसन्धानः सत्यः सत्यपरायणः स्नेयान् स्तवीयान् नेदीयान् तवीयान् दूरदर्शनः अणोरणीयानननुर् अन। गुरुराद्यो गरीयसाम् सदा योगः सदा भोगः सदा तृप्तः सदा शिवः सदा गतिः सदा सौख्यः सदा विद्यः सदोदयः सुघोषः सुमुखः सौम्यः सुखदः सुहितः सुहितः सुगुप्तो गुप्तिभृत् लोकाध्यक्षो तमेश्वरः इति असंस्कृतादिशतम् बृहद् बृहस्पतिर्वाग्मी वाचस्पतिरुदारधीः मनीषी धिषणो धीमा क्षेतुशीषो किराम्पतिः नैकरूपो नयोत्तुङ्गो नै नैकात्मा नैकधर्मकृ अविज्ञेयोपतर्क्यात्मा कृतज्ञः कृतलक्षणः ज्ञानगर्भोदयागर्भो रत्नगर्भः प्रभास्वरः पद्मगर्भो जगद्गर्भो हेमगर्भः सुदर्शनः लक्ष्मीवांसदशाध्यक्षो दृढीयानिन ईशिता मनोहरो मनोज्ञाङ्गो धीरो गम्भीरशासनः धर्मयूपोदयायागो धर्मनिमिमुनीश्वरः धर्मचक्रायुधो देवः कर्महाधर्मघोषणः अमोघवागमोघाज्ञो निर्ममोमोघशासनः सुरूपः सुभगस्त्यागी समयज्ञः समाहितः सुस्थितः स्वास्थभाक्स्वस्थो नीरजस्वो निरुद्धवः अलेपो निष्कलङ्कात्मा वीतरागो गतस्पृहः पश्येन्द्रियो विमुक्तात्मा नित्सपत्नो जितेन्द्रियः प्रशान्तोऽनधामर्ष मङ्गलं मल्हानयः अनीन्द्रगुपमाभूतो दृष्टिर्दैवमगोचरः अमूर्तो मूर्तिमानेको नैको नानैकतत्त्वदृक् अध्यात्मगम्यो गम्यात्मा योगविद्योगि वन्दितः सर्वत्र गः सदा भावि कृपालविषयार्थदृक् शङ्करः शम्वदो दान्तो दमी शान्तिपरायणः अधिपः परमानन्दः परात्मज्ञः परात्परः त्रिजगद्वल्लभूभ्यर्च्यस् त्रिजगन्मङ्गलोदयः त्रिजगत्पतिपूज्याङ्घ्रिस् त्रिलोकाग्रशिखामणिः ശതൃകാലോകോകധാകൂജ്യലോകൈക്കാരഥി പുരാണ പുരുഷ പൂർവ കൃതപൂർഗവിസ്സര ആദിദ പുരാണാദ്യരുദേവോ ജിവത യുഗമുഖ്യോ യുഗജജ്യേഷോ യുഗാരൃതിരേശ കളയാണവർ കളയാണ कल्यः कल्याणलक्षणः कल्याणप्रकृतिर्तीप्र कल्याणात्मा विकल्मषः विकलङ्कः कलातीतः कलिलग्नः कलाधरः देवदेवो जगन्नाथो जगद्बन्धुर्जगद्विभु जगद्भितैश्रीलोकज्ञः सर्वगो जगदग्रजः जगद चराचर जर गुरुगोप्यो गूढात्मा गूढगोचरः सद्यो जातः प्रकाशात्मा ज्वलज्ज्वलः सप्रभः आदित्यवर्णो धर्माभ सुप्रभः कनकप्रभः సువర్ణవర్ణోరుక్మాభ సూయకోటి సమ్రవ తపనీయ నిభస్కుంగో పాలాభో నల ప్రవ సంధ్యా హే మావస్ తప్పచామీ కరెవిష్టప్తనధాయ కనకాంచిరణ్యవర్ణ స్వర్ణా క్షాకుంభ నిభ ప్రవ జిమ్నాభోజాూపాభస్తప్త జాంబూ నద్యుతి దుధౌత కలధౌత్రీ ప్రదీప్ో హాటకద్యుతి शिष्टेशः पुष्टितः पुष्टः स्पष्टः स्पष्टाक्षरः क्षमः शत्रुघ्नो प्रतिघो मोघः शासिता स्वभोः शान्तिनिष्ठो मुनिज्येष् शिवदातिः शिवप्रदः शान्तितः शान्तिकृत् शान्तिः शान्तिमान्कामितप्रदः श्रेयोनिधिरधिष्ठान मप्रतिष्ठः प्रतिष्ठितः सुस्थिरस्थावरस्थास्नुः प्रतीयान् प्रथितः ऋतुः इति त्रिकालदर्श्यादिशतम् विद्वासावातरशनो निर्ग्रन्थेशो निरम्बरः निष्किञ्चनो निराशंसो ज्ञानचक्षुरमो मुहः तेजोराशिरनन्दौजा ज्ञानाब्धिशीलसागरः तेजोमयोमितज्योतिर्ज्योतिर्मूर्तिस्तमुपहः जगच्चूडामणिर्दीप्तः शम्बान् विघ्नविनायकः कलिघ्नः कर्मशत्रुघ्नो लोकालोकप्रकाशकः अनिद्रालुरतन्द्रालुर्जागरूकः प्रमामयः लक्ष्मीपतिर्जगज्योतिर्धर्मराजः प्रजाहितः मुमुक्षुर्बन्धमोक्षज्ञो जिताक्षोजितमन्मथः प्रशान्तरसशैलूषो भव्यपीटकनायकः मूलकर्ताखिलज्योतिर्मलघ्नो मूलकारणः आप्तो वागीश्वरः श्रेयां छायसोक्तिर्निरुक्तवा प्रवक्तावचसामीशो मारजितविश्वभाववित् सुतनस्तननिर्मुक्तः सुगतो हतदुर्नयः श्रीशः श्रीश्रुतपादाब्जौ पीतभीरभयङ्करः उत्सन्नदोषो निर्विघ्नो निश्चलो लोकवत्सलः लोकोत्तरो लोकपतिर्लोकचक्षुरपारधीः धीरधिबुद्धसन्मार्गः क्षुद्धः सूमितपूतवा प्रज्ञापारमितः प्राज्ञो यत् नियमितेन्द्रियः भदन्तो भद्रकृद्भद्रः कल्पवृक्षो वरभ्रदः समुन्मूलितकर्मारिः कर्मकाष्ठाशु कर्मण्यः कर्मठः प्रांशु येयादेयविचक्षणः अनन्तशक्तिरच्छेद्यस् त्रिपुरारिस्त्रिलोचनः त्रिनेत्रस्त्र्यम्बकस्त्रक्षः केवलज्ञानवीक्षणः समन्तभद्रः शान्तारिर्धर्माचार्योदयान्निधिः सूक्ष्मदर्शी जितानन्दः त्रिपालुर्धर्मदेशकः शुभञुः सुखसाद्भूतः पुण्यराशिरनामयः धर्मपालो जगत्पालो धर्मसाम्राज्यनायकः इति दिग्वासाद्यष्टोत्कर्षकम् म्नाम्पते तवामो नामान्यागमकोविदैः समुच्यतान्यनुध्यायन् पुमान्कूटस्मृतिर्भवे गोचरोऽपि गिरामासां तमवाग्गोचरो मतः श्रोता तथाप्रसन्दिग्धं सप्तो धीषफलं भजे त्वमतोऽसि जगद्बन्धुस् त्वमतोऽसि जगद्विषस् त्वमतोऽसि जगद्धाता त्वमतोऽसि जगद्धितः त्वमेकं जगदाञ्ज्योतस्त्वन्त्रिरूपोपयोगधा त्वन्त्रिरूपैकमत्यङ्गम् शुद्धानन्दचतुषयः त्वं पञ्च ब्रह्मतत्त्वात्मा पञ्चकल्याणनायकः षड्भेदभावतत्प्रज्ञस्त्वं सप्तलयसंग्रहः दिव्याष्टगुणमूर्तिस्त्वं नव केवललब्धिक दशावतारनिर्धार्यो मां पाहि परमेश्वर युष्मन्नामावली युद्ध विलसस्तोत्रमालया भवन्तम् अवस्यामः प्रसीतानुग्रहान् न इदं स्तोत्रमनुसृत्य पूतो भवति भाक्तिकः यः सम्पाठं पठत्येन तस्या कल्याणभाजनम् ततः सदेदं पुण्यार्थी पुमान् पठतु पुण्यभिः पौर्भूते श्रयं प्राप्तुं परमामभिलाषकः स्तुतिः पुण्यगुणोकीर्तिः स्तोता भव्यः प्रसन्नधीः तिष्ठितार्थो भवान् स्तुत्यः फलं नैशेयसंसुखम् यः स्तुत्यो जगृतां त्रयस्य पुनः स्तोता स्वयम् कस्यच ध्येयो योगिजनस्य यश्च नतरा ध्याता स्वयङ्कस्य च यो नन्त्री नयते नमस्कृतिमलम् नन्तव्यपक्षेक्षण स श्रीमान् च गुरु देवः पुरुः पावनः तं देवं त्रिदशाधिपार्जितपदम् घातिक्षयानन्तरम् प्रोत्थानन्तचतुष्टयं जिनमिनम् भव्याब्जिनीनामिनम् मानस्तम्भविलोकनानकजगन् मान्यं त्रिलोकीपतिम् प्राप्ता चिन्त्यबर्हिर्विभूतिमनघम् भक्त्या प्रवन्दा भक्त्या प्रवन्दामही इति प्रवन्दाम श्रीमज्जनिसहस्रनामस्तोत्रम्